सास्मिन् सकृदुच्चरिते श्रुते श्रुतम् हरति पापानि तथारोग्यम् प्रयच्छति रक्षाम् करोति भूतेभ्यो जन्मनाम् कीर्तनम् मम युद्धेषु चरितम् यन्मे दुष्टदैत्यनिबर्हणम् तस्मिन् श्रुते वैरिकृतम् भयम् पुंसाम् न जायते युष्माभिस्तुतयो याश्च ब्रह्म ऋषिभिः स्तुताः ब्रह्मणा च कृतास्तास्तु प्रयच्छन्ति शुभाम् मतिम् अरण्ये प्रान्तरे वापि दावाग्निपरिवारितः दस्युभिर्वावृतः शून्ये गृहीतो वापि शत्रुभिः सिंहव्याघ्रानुयातो वा वने वा वनहस्तिभिः राज्ञा क्रुद्धेन चाज्ञप्तो वध्यो बन्धगतोऽपि वा आघूर्णितो वा वातेन स्थितः पोते महार्णवे पतत्सु चापि शस्त्रेषु सङ्ग्रामे वृषदारुणे सर्वा बाधासु घोरासु वेदनाभ्यर्थितोऽपि वा स्मरन् ममैतच्चरितम् नरो मुच्येत सङ्कटात् मम प्रभावात् सिंहाद्यादस्य वो वैरिणस्तथा दूरादेव पलायन्ते स्मरतश्चरितम् मम ऋषिरुवाच इत्युक्त्वा सा भगवती चण्डिका चण्डविक्रमा पश्यताम् सर्वदेवानाम् तत्रैवान्तरधीयत तेऽपि देवा निरातङ्काः स्वाधिकारान्यथा पुरा यज्ञभागभुजः सर्वे चक्रुर्विनिहतारयः दैत्याश्च देव्या निहते शुम्भे देवरिपौ युधि जगद्विध्वंसके तस्मिन्महोग्रे तुलविक्रमे निशुम्भे च महावीर्ये शेषाः पातालमाययुः एवम् भगवती देवी सा नित्यापि पुनः पुनः सम्भूय कुरुते भूपजगतः परिपालनम् तयैतम् मोह्यते विश्वम् सैव विश्वम् प्रसूयते सा याचिता च विज्ञानम् तुष्टा ऋद्धिम् प्रयच्छति व्याप्तम् तयैतत्सकलम् ब्रह्माण्डम् मनुजेश्वर महादेव्या महाकाली महामारी स्वरूपया सैव काले महामारी सैव सृष्टिर्भवत्यजा स्थितिम् करोति भूतानाम् सैव काले सनातनी भवकाले नृणाम् सैव लक्ष्मीर्वृद्धिप्रदा गृहे सैवाभावे तथा लक्ष्मीर्विनाशायोपजायते स्तुता सम्पूजिता पुष्पैर्गन्धधूपादिभिस्तथा ददाति वित्तम् पुत्रांश्च मतिम् धर्मे तथा शुभाम् इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये 12ोऽध्यायः जगदम्बार्पणमस्तु प्रसीद भगवत्यम्ब प्रसीद भक्तवत्सले प्रसादम् कुरु मे देवि दुर्गे देवि नमोऽस्तु ते।